कृष्ण அவங்க வரலையா இல்ல ஏனா இவ்வளவு ஏன் வாங்கி வச்சுக்கிறேன் ஏன் இவ்வளவு லேட் பண்ணிட்டோம் டிஃபன் ஆச்சமா हरे कृष्णा शोभा माताजी हरे कृष्ण माताजी ऑडियो क्लियर ಇದೆಲ್ಲ ಹಾ ಕ್ಲಿಯರ್ ಇದೆ ಮಾತಾಜಿ ಎಸ್ ಓಕೆ Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna,
Hare Krishna to dear devotees, Dandavat Pranams to all the dear devotees. I welcome all of you on behalf of ISKCON Mangalore to this Shloka recitation program. On the auspicious day of Gita Jayanti, we are going to recite the entire 700 shlokas, which directly came from Lord's lotus mouth. So it's very auspicious to recite shlokas, Bhagavad Gita shlokas on this Ekadashi, and also it's a Gita Jayanti with the association of devotees. I would request all the devotees to please stay muted and follow the reciter. At the end of each chapter, all of us will recite Hare Krishna Mahamantra twice and continue to the next chapter. Let us start with the Mangalacharan. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Ajnanatimirandasya Jnananjanashalakaya Chakshurvunmilitam Yena Tasmai Shri Gurave Namaha. Shri Chaitanya Manobhishtam Sthapitam Yena Bhutale Swayam Rupaha Kada Mahyam Dadati Swapadantikam Vandeham Shri Guru Shri Yuta Padakamalam Shri Gurun Vaishnavamscha Shri Rupam Sagrajatam Sahagana Raghunathanvitam Tam Sajivam Sadvaitam Savadhutam Parijana Sahitam Shri Krishna Chaitanya Devam Shri Radha Krishna Padan Sahagana Lalita Shri Vishakhanvitamscha Nama Om Vishnu Padaya Krishna Prestaya Bhutale Shrimate Bhakti Vedanta Swamin Iti Namine Namaste Saraswati Deve Gauravani Pracharine Nirvishesha Shunyavadi Paschatya Deshatarine. Vancha kalpatarubhyascha kripa sindhubhya eva cha patitanam pavanebhyo vaishnavebhyo namo namaha. Namo mahavadanyaya Krishna prema pradayate Krishnaya Krishna Chaitanya namne gauratvishe namaha. He Krishna Karuna Sindhu Dinabandhu Jagatpate Gopesha Gopika Kanta Radha Kanta Namostute Tapta Kanchana Gaurangi Radhe Vrindavaneshwari Vrishabhana Sute Devi Pranamami Hari Priye. Jai Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadhara Shri Vasadi Gaura Bhakta Vrinda. Hare Krishna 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 Hare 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 Rama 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 Hare Hare. Hare Krishna. Before starting the recitation, let us start with the Gita Mahatmya. Atha Gita Mahatmya Gita Shastram Idam Punyam Yaha Pathet Prayatha Puman Vishnu Padam Avapnoti Bhaya Shukadiva Jitaha. If one properly follows the instruction of Bhagavad Gita, one can be freed from all the miseries and anxieties of life. One will be freed from all fears in this life, and one's next life will be spiritual. Gita Dhyayana Shilasya Pranayama Parasya Cha Naiva Santi Hi Papani Purva Janma Kritani Cha. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. Maline moche
अर्चनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्भसि स्नानं samsaramalanasanam. One may cleanse himself daily by taking bath in water. But if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita sugita kartavya किमन्ये शास्त्रविस्तरे या स्वयं पद्मनाभस्य mukha padmadvinisrita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read only any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literatures, and especially because it is spoken by the Supreme Personality of Godhead. Bharatamrita sarvasvam Vishnur Vaktradvinisrutam Gita Gangodakam Pitva Punarjanmana Vidyate. One who drinks the water of the Ganges attains salvation. So what to speak of one who drinks the nectar of Bhagavad Gita? Bhagavad Gita is the essential nectar of the Mahabharata, and it is spoken by Lord Krishna himself. Sarvopanishado gavo dugdha gopala nandanaha partho vatsaha sudhir bhokta dugdham gitamritam maha. This Gita-Upanishad, Bhagavad Gita, the essence of all the Upanishads, is just like a cow, and Lord Krishna, who is famous as a cowherd boy, is milking this cow. Arjuna is just like a calf, and learned scholars of and pure devotees are to drink the nectarian milk of Bhagavad Gita. Ekam shastram devaki putra gitam eko devo devaki putra eva eko mantrastasya namani yani karmapekam tasya devasya seva. Let there be one scripture only, one common scripture for the whole world, Bhagavad Gita. Let there be one God for the whole world, Sri Krishna. Let there be only one hymn, one mantra, one prayer, the chanting of his name. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Let there be one work only, the service of the Supreme Personality of Godhead. Hare Krishna. Hare Krishna. I would request His Grace Namanishta Prabhu, Temple President of ISKCON Mangalore, to inaugurate this recitation by reciting chapter 1. Hare Krishna Prabhuji. Dandavat Pranams. Shobha Mataji, can you please share the screen? Hare Krishna Mataji. Yes, I will do it. Is it visible, Mataji? Yes, yes. Hare Krishna Prabhuji. Okay. Prabhuji, even the ISKCON Radha. Okay. I didn't. Oh, sorry, Prabhuji. I didn't see this. Ram Sachidanapur even. Yes, Prabhuji. Okay, good. Sorry, Prabhuji. Thank you. Sorry. Ata pratamodhyayah Dhritarashtra uvacha dharmakshetre kurukshetre samaveta yuyusavaha mamaka pandavascheva kim akurvata Sanjaya uvacha Vishwa tu pandavani kam yudham duryodhana satha Acharyam upasangamya Raja vachanam abravit
पश्येतां पाण्डुपुत्राणाम् आचार्य महतीं चमूं व्यूढं द्रुपदपुत्रेण तव शिष्येन धीमता अत्र सुरा महेश्वारसा भीमार्जुना समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टिकेषु चैकितानः काशीराजश्च वीर्यवः पुरुजित् कुन्तिभोजश्च शैवश्च नरपुङ्गवः युधामन्युश्च विक्रान्ता उत्तमोजश्च वीर्यवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथः अस्माकं तु विशिष्टा ये तानि बोध द्विजोत्तमा नायका मम सन्न्यस्य संज्ञार्थं तन्न ते भवान् भीष्मश्च कर्णश्च कृपश्च समहीजयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीवितः नानाशास्त्रप्रहारणाः सर्वे युद्धविशारदः अपार्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तु इदम् एतेषां बलं भीमा अभिरक्षितम् अन्येषु च सर्वेषु यथा भागम् अवस्थितः भीष्मम् एव अभिरक्षन्तु भवन्तः सर्व एव हि तस्य संयमं हर्षं कुरु वृद्धं पितामहा सिंहनादं विनोदश्च शङ्खं दद्मो प्रतापवान् तथा शङ्खश्च भैर्यश्च प्रणवा नखगोमुखः सहसैव अभ्यहन्यन्ता सशब्दस्तु मूलो अभवत् तथा श्वेते ह्रिये युक्ते महती सन्दने स्थितौ माधवा पाण्डवश्चैव दिव्यशङ्खौ प्रदन्मतुः पाञ्चजन्या ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा विक्रोधरः अनंत विजयम राजा कुंतीपुत्रो युधिष्ठिरः नकुलो सहदेवश्च सुघोषमणिपुष्पकौ काशश्च परमेश्वरः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्च अभिराजितः द्रुपदो द्रौपदेयश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्खान् दद्मौ पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि वृधारयत् नभश्च पृथिवीं चैव तुमुलो अभ्यानुनादयन् अथा व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शास्त्र संपाते धनु उद्यम पांडवः ऋषिकेशं तदा वाक्यम् इदम् आहं महीपते अर्जुन उवाच सेनयोरुभयोः मध्ये रथं स्थाप्य मे अच्युता यावदेता निरीक्षेऽहं युद्धो काम अवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानः अवेक्षाहं य एते अत्र समागतः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रिया चिकीर्षवः संजय उवाच एवं मुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेत कुरु इति तत्र पश्यां स्थितां पार्थः पितॄन् अथ पितामह आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीं तथा स्वाशुरान् सौहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य च कौन्तेयः सर्वान् बन्धु अवस्थितान् कृपया पर्याविष्टो विषीदन्तमिदम् अब्रवीत् अर्जुन उवाच दृष्ट्वैवं स्वजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षस्य जायते गाण्डीवं संशते हस्तात् त्वक्चैव परिदह्यते न च शक्नोमि अवस्थातुं ब्रह्मतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो अनुपश्यामि हत्वा स्वजनमाहवे न कांक्षे विजयं कृष्ण न च राज्यं सुखानि च किं यो राजेन गोविन्द किं भोगे जीवितेन वा येषाम् अर्थे कांक्षितं नो राज्यं भोगा सुखानि च तामे अवस्थिता युद्धे प्रणवस्त्यक्तधनानि च आचार्य पितरा पुत्रा तथैव च पितामहः मातुला स्वशुरा पौत्रः
स्यातुलः सम्बन्धिनः तथा एतान् हन्तुमिच्छामि घ्नन्तोऽपि मधुसूदन अपि त्रिलोक्यराज्यस्य हेतो किं नु मही कृते निहत्य धातराष्ट्रान् का प्रीति स्वजनार्दन पापम् एवाश्रयेत् अस्मान् हत्वैतान् आततायिनः तस्मान्नाह वयं हन्तुं धातराष्ट्रान् स्वभावनः स्वजनं हि कथं हत्वा सुखिनः श्याम माधव यदि अपि एतेन पश्यन्ति लोभोपहत चेतसः कुलक्षय कृतं दोषं मित्रदोहे च पातकं कथं न ज्ञेयम् अस्माभिः पापात् अस्मान् निवर्तितुं कुलक्षय कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनः धर्मनष्टे कुलं कृष्णम् अधर्मभिभवति उत अधर्म अभिभवत् कृष्ण प्रदूषन्ति कुला स्त्रिया स्त्रीषु दुष्टासु वाष्णेया जायते वर्णशङ्करः शङ्करो नरकायै च कुलज्ञानं कुलस्य च पतन्ति पितरो हि येषां लुप्तपिण्डोदका क्रियाः दोषरेते कुलज्ञानं वर्णशङ्करकारकै उस्यन्ते जातिधर्मा कुलधर्मश्च शाश्वतः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दना नरके नियतं वासं भवति अनुशुष्मा अहो बतो महत् पापं कर्तुं व्यवसिता वयं यद् राजसुखलोभेन हन्तुं स्वजनमोदयतः यदि माम् अप्रतीकारम् अशास्त्रं शास्त्रपानयः धार्तराष्ट्ररणे हन्यु तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वा अर्जुना सांख्ये रथोपस्थोपाविशत् विसृज्य च शरीरं चापं शोकसंविघ्नमानसः श्री महाभारते शतसंस. Who will read the last portion? Yes. Somebody can read. इति श्रीमद्भगवद्गीतासु ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः. हरि बोल प्रभुजी, हरि बोल प्रभुजी. थैंक यू सो मच. हरे कृष्णा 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 हरे हरे राम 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 हरे हरे कृष्णा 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 हरे हरे राम राम हरे कृष्ण हरे. श्रीवासांगन प्रभुजी, हरे कृष्ण प्रभुजी. कृपया पूर्णाक्षरं विषेदन्तं इदं वाक्यम् मधुसूदन. हरे कृष्णा श्रीवासांगन प्रभुजी. हरे कृष्णा. कृष्णमिदं. यस प्रभुजी. संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः. ಪ್ರಭುಜಿ ನಿಮ್ದು ಆಡಿಯೋ ಚೆಕ್ ಮಾಡಿ ಪ್ರಭುಜಿ, ಕ್ಲಿಯರ್ ಇಲ್ಲ. ಹೌದಾ? ಹಾ, ಸ್ವಲ್ಪ ಹತ್ರ ಬಂದು ಹೇಳಿ ಆಡಿಯೋ. ಎಸ್. हरे कृष्ण. ಎಸ್ ಪ್ರಭುಜಿ, ಎಸ್ ಪ್ರಭುಜಿ. संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः. श्रीभगवान् उवाच कुतस्त्वा कश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरम् अर्जुन. क्लैब्यम् आस्मगमः पार्थ नैतत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठा परन्तप. अर्जुन उवाच कथं भीष्मम् अहं सांख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा हरिसूदन. गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरून् ह्यैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्. न चैतद्विद्मा कतरन्न गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामस्ते अवस्थिता प्रमुखे धार्तराष्ट्राः.
कार्पण्यदोषो अपतस्वभाव पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान् निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममापुनद्यात् यच्छोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमाम् असपत्नं ऋद्धं राज्यं सुराणाम् अपि चाधिपत्यम् संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तपः न योत्स्या इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तम् उवाच ऋषिकेशः प्रहसन् इव भारत सेनयोरुभयोर्मध्ये विषीदन्तम् इदं वचः श्रीभगवान् उवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश भाषसे गतासु न गतासूंश्च नानुशोचन्ति पंडिताः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपा न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ते धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो अनित्यास्तां स्थितिक्षस्व भारत यं हि न व्यतन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वन्योस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वम् इदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुम् अर्हति अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो अप्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्य शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनम् अजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेद्यन्त्यापो न शोषयति मारुतः अच्छेद्यो अयम् अदाह्यो अयम् अक्लेद्यो अशोष एव च नित्यः सर्वगतः स्थाणुर् अचलो अयं सनातनः अव्यक्तो अयम् अचिन्त्यो अयम् अविकार्यो अयम् उच्यते तस्मादेवं विदित्वैनं नानुशोचितुम् अर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाभावो नैनं शोचितुम् अर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मात् अपरिहार्य अर्थे न त्वं शोचितुम् अर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्य आश्चर्यवच्चैनम् अन्य शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यम् अवध्यो अयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुम् अर्हसि स्वधर्मम् अपि चावेक्ष्य न विकम्पितुम् अर्हसि धर्म्याद्युद्ध्यात् श्रेयो अन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारम् अपावृतं तथा सुखिनः क्षत्रिया पार्थ लभन्ते युद्धम् ईदृशम् अत चेत्त्वम् इमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्ययां संभावितस्य च कीर्तिर्मरणात् अतिरिच्यते भयादरणादुपरतं मांस्यन्ते त्वां महारथा येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम्
अवाच्यवादांश्च बहून् वदिष्यन्ति तव हिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्माद् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुख दुःखे समे कृत्वा लाभालाभौ जया जयौ ततो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि एषा ते अभीता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहा विक्रमनाशो अस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेहा कुरु नन्दन बहुशाखायनन्ताश्च बुद्धयो अव्यवसायिनाम् यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरता पार्था नान्यदस्तीति वादिनः कामात्मना स्वर्गपरा जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगैश्वर्य गतिं प्रति भोगैश्वर्या प्रसक्तानां तया अपहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्य विषया भेद निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावान् अर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्य सिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण्यावरं कर्म बुद्धियोगा धनञ्जय बुद्धौ शरणमन्विच्छ कृपणा फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चल समादावचला बुद्धिस्तदा योगम् अवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किं प्रभाषेत किम् आसीत व्रजेत किम् श्री भगवान् उवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेषु अनुद्विग्नमना सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्र निभिस्नेहस्तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मो अङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततोऽपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमादीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगस्तेषूपजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेष विमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो याशु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरव्युक्तस्य न चायुक्तस्य भावना न चाभवयतः शान्ति अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनो अनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावम् इवाम्भसि
तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणम् अचलप्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामयं प्रविशन्ति सर्वे स शान्तिम् आप्नोति न कामकामी विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति एषा भ्राम्यस्थितिः पार्था नैनां प्राप्य विमोहयति स्थित्वा स्याम् अन्तकाले अपि ब्रह्म निर्वाणं रिच्छति। हरे कृष्ण माताजी ನೀವೇ ಸೆಕೆಂಡ್ ಇದು ಓದ್ಬಿಡಿ ಮಾತಾಜಿ. ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। Thank you so much, Prabhuji. Hari Bol. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Rama Hare Rama, Rama Rama. Hare Rama, Rama Rama, Hare. Hare Krishna. His Grace Sachidanand Prabhuji, can you please start chapter 3? कृष्ण Hare Krishna. अथ तृतीयो अध्याय अर्जुन उवाच जायसि चेत् कर्मणा से मता बुद्धिर्जनार्दन तत् किं कर्माणि घोरे मां नियोजसि केशव मिश्रेण वाक्येन बुद्धिमोय शिव मे तदेकं वद निश्चित्य येन श्रेयोऽहम् आप्नुयाम्। श्रीभगवानुवाच लोके अस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां न कर्मणाम् अनारम्भान् नैष्कर्म्या पुरुषो अश्नुते न च संन्यासदेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणम् अपि जातु तिष्ठति अकर्मकृत् कार्यते हि अवशः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य यासे मनसा स्मरान् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्तु इन्द्रियाणि मनसा नियम्य आर्भते अर्जुन कर्मेन्द्रिये कर्मयोगम् आसक्ता स विशिष्यते। नियतं गुरु कर्मा त्वं कर्मयायो हि अकर्मणा शरीरयत्रापि चाते न प्रसिद्धयेत् अकर्मणा यज्ञार्थात् कर्मणो अन्यत्र लोको अयं कर्मबन्धना तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। सह यज्ञ प्रजा सृष्ट्वा पुरोवाच प्रजापति अनेन प्रसव विश्यध्वम् एष वो अस्तु इष्टकामदो देवान् भावयतेन ते देव भावयन्तु वः परस्परं भावयन्तः श्रेयपरम् अवाप्स्यत। इष्टभोगानि वो देव दास्यन्ति यज्ञभाविता ते दत्त अप्रदायेभ्यो यो भुङ्क्तेस्तेन एव स। यज्ञशिष्टाशिना सन्तो मुच्यन्ते सर्वकिल्बिषि मुञ्जते तु अगं पाप ये पच्यन्ति आत्मकारणात् अन्नाद् भवन्ति भूतानि पर्जन्यादन्न सम्भव यज्ञाद् भवति पर्जन्यो यज्ञकर्मा समुद्भव कर्म ब्रह्मोद्भवं विधि ब्रह्माक्षरा समुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवृत्तिं चक्रं न अनुवर्तयति यः अगायोरिन्द्रियारामो मोघं पार्थ जीवति। यस्तु आत्मा रतिरेव स्यात् आत्मतृप्ता च मानव आत्मानि एव सन्तुष्टास्तस्य कार्यं न विद्यते नैव तस्या कृतेनार्थो न कृतेन कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रय तस्मादासक्त सततं कार्यं कर्म समाचर। आसक्तो हि आचरन् कर्म परम् आप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आसिता जनकादया लोकसङ्ग्रामेवापि सम्पश्यान् कर्तुम् अर्हसि यद्यद् आचर्य श्रेष्ठात् तत्तत् एव तरो जना स यत् प्रमाणं कुरुते लोकस्तत् अनुवर्तते न मे पार्थस्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तम् अवाप्तव्यं
वर्त एव च कर्मणि यदि अहं न वर्तेयं जातु कर्मणि अतेन्द्रिता मम वर्तमानो वर्तन्ते मनुष्या पार्थ सर्वशः उस्थितेरो इमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्तास्याम् उपहन्यमाम इमां प्रजा शक्तकर्माणि अविद्वांसो यथा कुर्वन्ति भारत कुर्यात् विद्वांस तथा शक्ताः चिकीर्षु लोकसङ्ग्रहं न बुद्धिभेदं जानयेत् अज्ञानं कर्म संगीनां जोषे सर्वकर्माणि विद्वान् युक्ता समाचरान् प्रकृते क्रियमाणानि गुणे कर्माणि सर्वशः अहंकारान् विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तो महाभावो गुणकर्मा विभागयो गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतिर्गुणाः सम्मूढा सज्जते गुणाः कर्मसु तान् कृष्णो विदो मण्डान् कृष्णविन्ना विचालयत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निरासे निर्ममो भूत्वा युद्धस्व विगता ज्वरा एमे मतम् इदं नित्यम् अनुतिष्ठन्ति मानवा श्रद्धवन्तो अनुसूयन्तो मुच्यन्ते ते अपि कर्मभिः ये तु एतत् अभ्यसूयन्तो न अनुतिष्ठन्ति मे मतम् सर्वज्ञाना विमूढां तान् विदीनष्टान् अचेतसा सदृशं चेष्टते स्वसाय प्रकृते ज्ञानवान् अपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्य अर्थे रागद्वेषौ व्यवस्थितौ तयो नावशम् आगच्छेत् तौ हि अस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मः स्वनुष्ठितः स्वधर्मे धर्मं श्रेया परधर्मो भयावहः अर्जुन उवाच अतः केन प्रयुक्तो अयं पापं चरति पुरुषः अनिच्छन् वर्ष्णेय बलवादिव नियोजिता रे भगवान् उवाच काम एषा क्रोध एषा रजोगुणा समुद्भवा माशानो मा पाप्मा विधियेन हि वैरिणां धूमेनावृयते वह्निर् यथा दर्शो मलेन च यथा उल्बेनावृतो गर्भात् तथा तेनादम् आवृतं ज्ञानम् एतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेण अनलेन च इन्द्रियाणि मनोबुद्धिर् अस्य अधिष्ठानम् उच्यते एतैर्विमोहयति एषा ज्ञानम् आवृत्य देहिनाम् तस्मात् त्वम् इन्द्रियाणि आदौ नियम्य भरताशवा पामानं प्रजायेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराणि आहुः इन्द्रिये वा परमं मनसस्तो परा बुद्धिर् यो बुद्धे परतस्सुहा एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानम् आत्मना जय शत्रु महाभावो कामरूपां दुराशतम् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे कर्मयोगो नाम तृतीयो अध्याय। हरि बोल प्रभु जी, थैंक यू। हरे कृष्णा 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 हरे हरे राम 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 हरे हरे कृष्णा कृष्णा हरे राम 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 हरे। Subhuddhi Damodar Prabhu ji is not there, so Hare Krishna. अथ चतुर्थोऽध्यायः ज्ञानयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मनोरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेहा महता योगो नष्टः परन्तपा स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयं त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप
अजोऽपि सन् अव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामीति सो अर्जुन वीतराग भय क्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञान तपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्ता इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मा फले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्या कर्मया पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्ण कर्म कृत् यस्य सर्वे समारम्भाः कामा संकल्पवर्जिताः ज्ञानाग्निदग्ध कर्माणं तमाहुः पंडितं बुधाः त्यक्त्वा कर्मफलसंगं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किंचित् करोति सः निराशीर्यत चित्तात्मा त्यक्तः सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छलाभ संतुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेव परे यज्ञं योगिनः पर्युपासते ब्रह्माग्नावर परे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्राद्रि इन्द्रियाण्येन्ये सम्यवाग्निषु जुह्वति शब्दादीन् विषयानन्या इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणाकर्माणि चापरे आत्मसंयम योगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञाः योगयज्ञास्तथा परे स्वाध्याय ज्ञान यज्ञाश्च यतयः संशिताव्रतः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामापरायणः अपरे नियताहारः प्राणान् प्राणेषु जुह्वति सर्वेप्येते यज्ञविधो यज्ञाक्षपितकल्मषाः यज्ञशिष्टामृता भुजो यान्ति ब्रह्मा सनातनम् नायं लोकोऽस्य यज्ञस्य
कुतोऽन्यः कुरु सत्तमः। एवं बहुविधा यज्ञः वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे। श्रेयान् द्रव्यमयाद् यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिला पार्थ ज्ञाने परिसमाप्यते। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मनथो मयि। अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव व्रजिनं सन्तिरिष्यसि। यथैदांसि समिद्धोऽग्नि भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति। श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति। अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति। नायं लोकोऽस्ति न परो न सुखं संशयात्मनः। योग संन्यस्य कर्माणं ज्ञान संचिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय। तस्मज्ञान सम्भूतं हृत्स्थं ज्ञानासीनात्मनः चित्त्वैनं संशयं योगम् आत्तिष्ठोत्तिष्ठ भारत। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानयोगो नाम चतुर्थोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम राम हरे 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 कृष्णा हरे हरे कृष्णा राम राम हरे राम राम हरे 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 हरे। हरे कृष्णा। गुरुराज प्रभु जी। यस प्रभु जी, कैन यू प्लीज अनम्यूट? यस, हरे कृष्ण माता जी। हरे कृष्ण प्रभु जी। यस, हरे कृष्ण। हरे कृष्ण। अथ पंचमोऽध्यायः संन्यासयोगः। अर्जुन उवाच संन्यासं कर्मणं कृष्ण पुनर्योगं च संशसि यच्छेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्री भगवानुवाच संन्यासं कर्मयोगश्च निश्चयास् करावुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। ज्ञेयस्य नित्य सन्यासी यो न द्वेष्ट न कांक्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात्म मुच्यते। सांख्य योगो पृथक् बालः प्रवदन्ति न पंडितः एकमप्यातितं सम्यग् उभयो विन्दते फलम्। यस्तांके प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं सांख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तु योगतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते। नैव किंचित् करोमीति युक्तो मन्यते तत्त्ववित्
पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसर्जन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तते इति धारयान् ब्रह्मण्यदाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्बसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा संन्यासस्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वन्तकर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैवासकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन त्वज्ज्ञानं येषां नाशितमात्मनः तेषामादित्यवज्ञानं प्रकाशायति तत्परम् तद्बुद्धयस्तदात्माना तन्निष्ठा तत्परायणः गच्छन्त्या पुनरावृत्तिं ज्ञाननिर्धूतः कल्मषः विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिता समदर्शिनः इहैतिर्जितः सर्गो येषां श्यामे स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थितः न प्रयस्येत्प्रियं प्राप्य नोत्विजेत्मा प्रयच्चा प्रियं स्थिरबुद्धिरसुमूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वयुक्तात्मा विन्दात्यात्मनि यस्तुकं स ब्रह्मयोगो युक्तात्मा सुखमक्षयमश्नुते एहि स्पंशर्षजा भोगा दुःखयो नवयेवते आद्यवन्तवन्त कौन्तेय न तेषु रमते बुधः शक्नोति हैवयं सोढुं प्राक्यरीविमोक्षणात् कामक्रोधोद्भवं वेगं सयुक्ता सुसखी नरः योऽन्तः सुकोऽन्तरारामा तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतो अधिगच्छति लभन्ते ब्रह्म निर्वाणं मुषयः क्षीणकल्मषः छिन्नद्वैदयतात्मानः सर्वभूतहिते रतः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शात् गत्वा बहिर्बाह्यां चक्षुष्वेवान्तरे भ्रुवोः प्राणपानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनो बुद्धि मुनिर्मोक्षपरायणः विगतेच्छय भयक्रोधो यः सदा मुक्त एव सा भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां
ज्ञात्वा मां शान्तिरुच्यते। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे संन्यास योगो नाम पंचमोऽध्यायः। हरि बोल। हरे हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण हरे राम राम हरे हरे हरे, हरे कृष्ण हरे हरे राम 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 हरे हरे, हरे कृष्ण हरे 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 राम राम हरे हरे। Devika Mataji, Krishnan Prabhu has joined. Hare Krishna Mataji. I think he has not joined. I am not able to find Krishnan Prabhu. Okay, let us continue. अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च नानिरग्निर्न चाक्रियः। यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव। नस्य सन्न्यस्य संकल्पो योगी भवति कश्चन। आरुरुक्षो मुनिर्योगं कर्म कारणमुच्यते। योगारूढस्य तस्यैव शमः कारणमुच्यते। यदा हीनेन्द्रियार्थेषु न कर्म स्वनुच्छज्यते सर्वसंकल्प सन्न्यासी योगारूढस्तदोच्यते। उद्धरेदात्मनात्मानं नात्मानम् अवसादयेत्। आत्मैव हि आत्मनो बन्धुः आत्मैव रिपुरात्मनः। बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः। अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। जितात्मनः प्रशान्तस्य परमात्मा समाहितः। शीतोष्णा सुख दुःखेषु तथा मानापमानयोः। ज्ञान विज्ञान तृप्तात्मा कूटस्थो विजितेन्द्रियः। युक्त इत्युच्यते योगी समालोष्टाश्मकाञ्चनः। समालोष्टाश्मकाञ्चनः। सुहृन्मित्रायुदासीना मध्यस्थद्वेषबन्धुषु साधुष्वपि च पापेषु समा बुद्धिर्विशिष्यते। योगी युञ्जीता सततम् आत्मानं रहसि स्थितः। एकाकी यत चित्तात्मा निराशीर्परिग्रहः। शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः। नात्युच्छ्रितं नातिनीचं चैलाजिना कुशोत्तरम्। तत्रैकाग्रं मनः कृत्वा यथा चित्तेन्द्रियाक्रियः। उपविश्यासने युञ्जात् योगामात्मा विशुद्धये। समं कायाशिरो ग्रीवं धारयन् अचलं स्थिरः। सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः। मनः संयम्य मच्चित्तो युक्त आसीत मत्परः। युञ्जीनेवं सदात्मानं योगी नियतमानसः। शान्तिनिर्वाण परमां मत्संस्थामधिगच्छति। नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः। न चाति स्वप्नशीलस्य जागृतो नैव चार्जुन। युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यदा विनियतं चित्तं
आत्मनेवावतिष्ठते निस्पृह सर्वकामेभ्यो युक्ता इत्युच्यते तदा यथा दीपो निवातस्थो नेङ्गते सोमपास्मृता योगिनो यत चित्तस्य युञ्जतो योगमात्मनः यत्रोपारमते चित्तं निरुद्धं योगसेवयः यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखम् आत्यन्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा च परं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्यात् दुःखसंयोगः वियोगं योगसञ्जितम् सनिश्चयेन योक्तव्यो योगो निर्विण्णचेतसा संकल्पा प्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियाग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मा संस्थं मनः कृत्वा न किंचिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलम् अस्थिरं ततस्ततो नियमेतत् आत्मनेवावशं नयेत् प्रशान्त मनसं ह्येनं योगिनं सुखमुत्तमम् उपेति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन् एवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च महि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमासितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपमेन्य सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिवासुदुष्करम् श्री भगवान् उवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयात्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्त्यो वाप्तुमुपायुतः अर्जुन उवाच अयति हि श्रद्धयोपेतो योगाच्चलितमानसः अप्राप्य योग संसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नो भय विभ्रष्टः छिन्नाभ्रामिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणा पतिः एतन्मे संशयं कृष्ण चेतुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य चेतान्नाह्युपपद्यते श्री भगवान् उवाच पार्थ नैवेह नामुत्र विनाशस्त्यस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः
शुचीनां श्रीमतां गेहे योगा भ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदैहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दः ब्रह्माति वर्तते प्रयत्नात् यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धः ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्याश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ता तमो मतः। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयम योगो नाम षष्ठोऽध्यायः। श्री कृष्णार्पणमस्तु। हरे कृष्णा हरे कृष्णा हरे कृष्णा हरे कृष्णा हरे कृष्णा हरे हरे राम हरे राम हरे कृष्णा हरे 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 राम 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 हरे हरे। हरे कृष्णा। गौरी श्यामदास प्रभु जी हरे कृष्णा। हरे कृष्णा माता जी हरे कृष्ण दंडवत प्रणाम। हरे Can you please on your video, Prabhuji? Your video is off. कृष्ण हरे कृष्ण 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 हरे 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 राम अथ सप्तमो अध्याय भगवद् ज्ञान। श्री भगवान उवाच मयि आसक्तः मनः पार्थ योगं युञ्जत् मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं नेयं सविज्ञानम् इदं वक्ष्यामि अशेषतः यद् ज्ञात्वा नेह भूयो अन्यत् ज्ञातव्यम् अवशिष्यते मनुष्याणां सहर्षेषु कश्चित् यतति सिद्धये यतताम् अपि सिद्धानां कश्चिन्मा वेदि तत्त्वतः भूमिरापो अनलो वायुः खं मनो बुद्धिरेव च अहंकारम् इति मे भिन्ना प्रकृतिरष्टधा अपरेयम् इतस्तु अन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद् योनीनि भूतानि सर्वाणि इति उपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं न अन्यत् किंचित् अस्ति धनंजय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसो अहमप्सु कौन्तेय प्रभास्मि शशि सूर्ययो प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्च अस्मि विभावसौ जीवनं सर्वभूतेषु तपश्च अस्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमताम् अस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामराग विवर्जितं धर्माविरुद्ध भूतेषु कामो अस्मि भरतर्षभ ये चैव सात्विका भावा राजस्तामसाश्रये मत्त एवेति तान् विद्धि न तु अहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैः एभिः सर्वमिदं जगत् मोहितं न अभिजानात् माभ्यः परमव्ययम् दैवी हि एषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायाम् एतां तरन्ति ते
न मां दुष्कृतनो मूढ़ा प्रपद्यन्ते नराधमः माया अप्रतिज्ञाना आसुरं भावमाश्रिता चतुर्विधा भजन्ते मां जना स्मृतनो अर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्तो एक भक्तिर्विशिष्यते प्रियो हि ज्ञानिनो अत्यर्थम अहम सच मम प्रियः उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेव अनुत्तमां गतिं बहुनां जन्मनामन्ते ज्ञानवान् मा प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामे तैर्हृतज्ञानः प्रपद्यन्ते अन्य देवता तम तम नियमम् आस्थाय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्तः श्रद्धया अर्चितुम् इच्छति तस्य तस्य अचलां श्रद्धां तामेव विदधाम्यहम् सतया श्रद्धया सतया श्रद्धया तस्य आराधनम् ईहते लभते च ततः कामान् मय्येव विहितानि तान् अन्तवत्तु फलं तेषां तद्भवति अल्पमेधसां देवान् देव्यजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तमापन्नं मन्यते माम बुद्धयः परं भावम् अजानन्तो मम अव्ययम् अनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढो अयं न विजानाति लोको माम् अजम् अव्ययम् वेदाहं सम्तीतानि वर्तमानानि च अर्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छा द्वेष समुत्थेन द्वंद्व मोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां तु अन्तगतं पापं जनानां पुण्यकर्मणां ते द्वंद्व मोह निर्मुक्ता भजन्ते मां दृढता जरा मरण मोक्षाय माम् आश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाण काले अपि च मां ते विदुर्युक्तचेतसः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्ण अर्जुन संवादे भगवद ज्ञान नाम सप्तमो अध्यायः। हरि बोल। थैंक यू प्रभु जी। हरे कृष्णा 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 हरे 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 राम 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 हरे कृष्णा हरे कृष्णा हरे हरे। हरे कृष्णा। प्रेरणा माता जी। हरे कृष्ण माता जी, दंडवत प्रणाम। दंडवत प्रणाम माता जी। हरे कृष्ण। अतः अष्टमोऽध्यायः अक्षर ब्रह्म योगो नामः। अर्जुन उवाच किं तद् ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावो अध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्म संनितः अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम् अधियज्ञो हमेवात्र देहे देहभृतांवर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावं याति नास्त्यत्र संशयः।
यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मयि अर्पितमनो बुद्धिर्मामे वैशस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणं मनुशासितारं मनोरणीयां समनुस्मरेद्यः सर्वस्य धातरमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्याधायात्मनः प्राणम् आस्थितो योगधारणाम् ॐ इत्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्था नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवना लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद् ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां ते होरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वा प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसम्यके भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे अवशः पार्थ प्रभवत्यहरागमे परस्तस्मात् तु भावोऽन्यो व्यक्तो अव्यक्तात् सनातनः यस सर्वेषु भूतेषु नश्यत्तु न विनश्यति अव्यक्तो अक्षर इति उक्तस्तम् आहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्था भक्त्या लभ्यस्त्वनन्यया यस्यान्तः स्थानि भूतानि येन सर्वमिदं ततम् यत्र काले त्वनावृत्तम् आवृत्तं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिर्रः शुक्लः षण्मासा उत्तरायणं तत्र प्रायात गच्छन्ति ब्रह्म ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गतिः येते जगतः शाश्वते मते एकया यात्यनावृत्तं मन्यया वर्तते पुनः नैते सिद्धि पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानम् उपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर ब्रह्म योगो नाम अष्टमोऽध्यायः। हरि बोल माता जी। हरे कृष्णा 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 हरे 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 राम हरे राम हरे कृष्ण हरे कृष्ण हरे कृष्ण राम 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 हरे हरे कृष्णा। Yes, Bimala Mataji, can you please unmute? Hare Krishna, Bimala Mataji. Sorry, it's again muted, Mataji. Can you please unmute? Yes, Mataji. Hare Krishna, Mataji. Hare Krishna. Dandavat pranams. Hare Krishna. Hare Krishna. Param Guhya Gyan Namno Navamo Adhyayah. Shri Bhagavano Vacha Idam Tute Guhyam Tam Prabhakshyami Anasuyave Jnanam Vijnanam Saitam Yajgyatva Mokshase Asupar.
राजविद्या राजगुह्यं पवित्रं मितमुत्तमं प्रभिक्षामि गमं धमर्यं सुसुखं कर्तुम् अपव्ययम्। श्रद्धाधाना पुरुषा धर्मस्य यस्य परं तपः अप्राप्यमा निवर्तन्ते मृत्यु संसार वतर्मणि। मया तत्त्वमिदं सर्वं जगत् अव्यक्त मूर्तिना मतस्थानि सर्वभूतानि न चाहं तेषु अवस्थितः न च मस्तानि भूतानि पश्य मे योगमेश्वरं। भूतभृतश्च भूतस्थो ममात्मा भूतभावनः। यथाकाशस्थो नित्यं वायु सर्वत्र को महान् तथा सर्वाणि भूतानि मतस्थानि युक्तारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पयस्ये पुनस्तानि कल्प विसर्जाम्यहम्। प्रकृतिं स्वाम अष्टभ्य विसर्जामि पुनः पुनः भूतग्रामीम् इमं कृतसन् अवसं प्रकृते अवसात् न च मातानि कर्माणि निबन्धन्ति धनञ्जय। उदासीन बदासीनम् असक्तं तेषु कर्मसु मया दक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगदधि परिवर्तते अवजानान्ति मामूढा मानुषी तनुमाश्रितं परं भावं जानन्तो मम भूत महेश्वरम्। मोगासा मोघ कर्माणु मोघ ज्ञाना विचेतसः राक्षसी मासुरी चैव प्रकृतिं मोहिनी श्रुता। महात्मानस्तु मा पार्थ दैवी प्रकृतिमाश्रिता भजन्त्य अनन्यमनसो ज्ञात्वा भूतादिम् अव्ययम्। सततं कीर्तयन्तो मा यजन्तश्च दृढव्रताः नमस्यन्तश्च महाभक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चापन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखः। अहं कीर्तुर् अहं यज्ञं स्वधाय अहमौषधं मंत्रो अहं मेवाज्य अहमे निग्रहं हुतं। पितामहस्य जगतो माता दाता पितामह वेदं पवित्र ओंकार ऋक्षां यजुरेव च। गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभव प्रलयः स्थानं निदानं बीजम् अपव्ययम्। उपाहृत अहं वर्षं निग्रहाणां युत्सृजामि च अमृतं चैव मृत्युश्च सदश्चाहम् अर्जुनः। त्रैविधा मा सोमपः पूत पापा यज्ञैरिष्ट्वा स्वर्ग गतिं प्राप्तयन्ते ते पुण्यमासाद सुरेन्द्र लोका मशन्ति दिव्यान् दिवि देव भोगान्। ते तं भुक्त्वा सर्वलोकं विशालं क्षीणे पुण्यमृत्युलोकं विशन्ति। एवं त्रिधर्ममनुप्रपन्ना गता गतं काम कामा लभन्ते। अनन्याश्च यन्तो मा ये जना पर्युपासते तेषां नित्ययुक्तानां योगक्षेमं वहाम्यहम्। ये अब अन्य देवता भक्ता यजन्ते श्रद्धान्विता ते अपि मामेव कौन्तेय यतन्त्य अस्य विधि पूर्वकम्। अहं हि सर्वज्ञानां भोक्ता च प्रभुरेव च। अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च। न तु मामापि जानन्ति तत्त्वेनातश्चवन्ति ते। यान्ति देवव्रता देवा पितृयान्ति पितृव्रता भूतानि यान्ति भूतेजा यान्ति मदाजिनो अपि माम्। पत्र पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त अपृहृत असनामि प्रियतात्मनः। यत् करोसि यद् स्नासि यजहोसि ददासि यत् पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम्। शुभाशु फलेरेवं मोक्ष्यसे कर्म बंधने संन्यास योग युक्तात्मा विमुक्तो मामुपैष्यसि। समो अहं सर्वभूतेषु न मे द्वेषो अस्ति न प्रियः। ये भजन्ति तु मा भक्त्या मयि तेषु चाप्यहम्। अपि चेतु दुराचारो भजते मामन्यभाक् साधुरेव समन्तव्यः
सम्यगसितो हि सः क्षिप्रं भवति धर्मात्मा शाश्वतशान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति माहि पार्थ व्यपाश्रित्य ये अपि सयुपापयोनिः स्त्रियो वैश्यास्तथा शूद्रास्ते अपि यान्ति परां गतिम् किम पुनर्ब्रह्मणा पुण्या भक्ता राजर्षयस्तथा अनित्यम असुखम लोकम अमिम इमं प्राप्य भजस्व मां मन मना भव मद्भक्तो अधाजी मा नमस्कुरु मामे वैश्ययुक्तेव मात्मानं मत्पारायणा। हरे कृष्णा। हरे ओम तत्सत् इति श्रीमद्भगवत गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्री श्री कृष्ण अर्जुन संवादे परम गुह्य ज्ञान नामनो नवमः अध्यायः। हरे हरि बोल, हरि बोल माता जी। हरे कृष्ण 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 हरे हरे, हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण कृष्ण हरे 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 राम हरे राम हरे कृष्ण प्रभु जी। कमलेश गोविंदास प्रभु जी। Yes, Prabhuji. Can you please unmute? हरे कृष्ण माता जी। हरे कृष्ण प्रभुजी। श्री भगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रियमन्याय विक्ष्यामि हितकाम्यया न मे विदुः सुरगणा प्रभवां न महर्षयः अहम् अधीर्हि देवानां महर्षीणां च सर्वशः यो माम् अजम् अदादिं च वेत्ति लोकामहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानम् असम्मोह क्षमः सत्यं दमः समः सुखं दुःखं भवो भावो भयं चाभ्यम् एव चाहिंसा संस्था तुष्टिस्तपोदानं यशो यशः भवन्ति भवभूतानां मत्ता एव पृथग्विदः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावमनसा जाता येषां लोका इमः प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सो विकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां भूतभावा समन्वितः मच्चित्ता मद्गतः प्राणा बोधायांस्तः परं परं कथायतांश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगन्तं येन माम् उपयान्ति ते तेषाम् एवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयामि आत्मभावस्तु ज्ञानदीपेन भास्वत। अर्जुन उवाच परब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम् अहुस्त्वं ऋषयः सर्वे देवर्षिर्नारदस्तथा असीतो देवलोऽप्यासा स्वयं चैव ब्रवीसि मे सर्वमेतत्कृतं मन्ये यन्मां वदसि केशव नाहि ते भगवान् व्यक्तिं विदुर्देवा न दानवः स्वयं एवात्मनात्मानं वेत्ता त्वं पुरुषोत्तमा भूतभावेन भूतेश देवदेव जगत्पते वक्तुम् अर्हसि अशेषेण दिव्या हि आत्मविभूतयः याभिर्विभूतिर्लोकान् इमां त्वं व्यप्यतस्थितति कथां विद्याम् अहं योगी त्वं सदा परिचिन्तयां केषु केषु च भावेषु चिन्त्योऽसि भगवान् मया
विस्तारेणात्मनो योगां विभूतिं च जनार्दन भूयान् कथया तृप्तिर्हि शृण्वतो नास्ति मे मृताम् श्रीभगवानुवाच अन्तास्ते कथयिष्यामि दिव्या हि आत्मविभूतयः प्रार्थयन्तः कुरुश्रेष्ठ नास्ति अन्तो विस्तृतय मे अहम् आत्मा गुडाकेश सर्वभूतस्य स्थितः अहम् आदिश्च मध्यंश्च भूतानाम् अन्त एव च आदित्यानाम् अहं विष्णुर्ज्योतिषां रविरांसिनां मरीचिर्मारुताम् अस्मि नक्षत्राणाम् अहं शशि वेदानां सामवेदोऽस्मि देवानाम् अस्मि वासवः इन्द्रियाणां मनसश्चास्मि भूतानाम् अस्मि चेतसां रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षराक्षसां वसूनां पावकश्चास्मि मेरुशिखराणाम् अहं पुरुधासां च मुख्यां मां विद्धि पार्थ बृहस्पतिं सेनिनाम् अहं स्कन्धा सरसाम् अस्मि सागराः महर्षीणां भृगुरहं गिरम् अस्मि एकम् अक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयाम् अश्वत्था सर्ववृक्षाणां देवर्षीणां च नारदा गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चश्रवसं सवम् आश्वानां विद्धि माम् अमृतो भवाम् ऐरावतं गजेन्द्राणां नराणां च नराधिपाम् आयुधानाम् अहं वज्रं धेनूनाम् अस्मि कामधुक् प्रजानां चास्मि कन्दर्पः सर्पाणाम् अस्मि वासुकी अनन्तश्चास्मि नागानां वरुणो यादसाम् अहं पितॄणाम् आर्यमा चास्मि यमः संयमतम् अहं प्रह्लादश्चास्मि दैत्यानां कालः कालायतम् अहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पावनः पावनामस्मि रामः शास्त्रभृतम् अहं जशनं मकरश्चास्मि स्रोतसम् अहं जाह्नवी सागराणाम् अधिरन्तश्च मध्यां चैवहमर्जुन आध्यात्मा विद्यानां वादः प्रवदताम् अहम् अक्षराणाम् अक्षरोऽस्मि द्वन्द्वः समक्षयः च अहम् एवाक्षयः कालो धातां विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यतम् कीर्तिः स्त्रीर्वक्षनारीणां स्मृतिर्मेधा धृतिः समः बृहत्साम तथा सामानां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्युतां चलायतम् अस्मि तेजस्तेजाविताम् अहं जयोऽस्मि व्यावसायोऽस्मि सत्त्वं सत्त्वानाम् अहं ऋषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनाम् अपि अहं व्यासः कवीनाम् उशना कविः दण्डो दमयिताम् अस्मि नीतिरस्मि जिगीत्साम् मनूनां चैव नां गुह्यानां ज्ञानवताम् अहं यच्चापि सर्वभूतानां बीजं तत् अहमर्जुन न तत् अस्ति विनाशाय स्यान् मया भूतान् चराचरं नातोऽस्ति मम दिव्यानां विभूतिं परन्तप एष तुद्देष्टा प्रोक्तो विभूतेर्विस्तरो मया यद्यद् विभूतिस्मात् सत्त्वं श्रीमद् ऊर्जितमेव च
तत्तत् एवागच्छत्वां मम तेजोंश संभवान् अथवा बहुनैतेन किं ज्ञात्वेन अथवार्जुन विस्तराभ्ययम् इमं कृत्स्नम् एकांशेन स्थितो जगत्। हरिः ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूति योगो नाम दशमोऽध्यायः। हरे बोल प्रभु जी। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। कृष्ण हरे हरे कृष्ण हरे राम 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 हरे कृष्ण Yes, Krishna Meni Mataji. Dandavat pranams Mataji and all Prabhujis. Hare Krishna for all the devotees. Hare Krishna. Dandavat pranam Mataji. Hare Krishna. Dandavat pranams. Ata ekadasodhyayah Vishwarupa Sandarshana Yogaha. Hare Krishna. Arjuna uvacha Madanuggrahaya paramam guhyam adhyatma sangitam yatvayoktam vachastena moho ayam vigato mama bhavapyayau hi bhutanam shrutau vistaraso maya त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम् एवमेतत् यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतसो अथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्चाश्चर्याणि भारत इहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवम् अनन्तम् विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि बाहसदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकथा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वान् उरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वत धर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम्। Hare Krishna Mataji. 1 second, I'll mute everyone. There is a problem. Yes, Mataji. Now you can unmute and you can recite Mataji. Sorry.
Yes, ma'am. Hare Krishna. द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यदितं महात्मन् अमीहि त्वां सुरसङ्घा विशन्ति केचित् भीताः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्या विश्वेश्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ते त्वां विस्मिताश्च सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बाहुबाहुरपादं बहूदरं बहुदंष्ट्राकरालं दृष्ट्वा लोकाः प्रव्यदितास्तथाहम् नभस्पृशं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यदितान्तरात्मा धृतिं न विन्दामि समं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमीच्य त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्गैः भीष्मो द्रोणः सूतपुत्रस्तदासौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचित् विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समुद्रवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समुद्रवेगाः लेलिह्यसे ग्रसमानः समन्तान् लोकान् समग्रान् वदने ज्वलब्धिः तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्राः प्रतपन्ति विष्णु आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम्। श्री भगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋते अपि त्वां न भविष्यन्ति सर्वे ये अवस्थिताः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व प्राच्यं समृद्धम् मयैवैते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जहिमा व्यतिष्ठ युध्यस्य जेतासि रणे सपत्नान्। संजय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतः प्रणम्य। अर्जुन उवाच स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन न मेरन्महात्मन् गरीयसे ब्रह्मणो अप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया तत्तं विश्वमनन्तरूपा वायुर्यमो अग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वः
पुनश्च भूयोऽपि नमो नमस्ते। नमः पुरस्तादत पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः। सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चापहासार्थम् असत्कृतोऽसि विहारशय्यासन भोजनेषु एकोऽथवाप्यच्युत तत्समक्षं तत्क्षामये त्वाम् अहमप्रमेयम्। पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्तव्यधिकः कुतोऽन्यो लोकत्रये अपि अप्रतिमप्रभाव। तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वाम् अहम् ईशम् ईड्यं पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम्। अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास। किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम्। न वेदयज्ञाध्ययनैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्य अहं नु लोके द्रष्टुं त्वदन्येन कुरु प्रवीरा। मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमीदृग्ममेदं व्यपेदभिः प्रीतमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य। संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा। अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। नाहं वेदैर्न तपसा न दानेन न चेच्यया शक्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्या अहमेवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। मत्कर्म कृन्मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव। यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव। नारायण नमोऽस्तुते सर्वं श्रीकृष्णार्पणम्। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रं श्रीकृष्णार्जुनसंवादे विश्वरूपसन्दर्शनयोगो नाम एकादशोऽध्यायः। हरे कृष्णा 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 हरे कृष्ण हरे राम हरे राम राम हरे हरे। राम राम हरे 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 कृष्णा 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 हरे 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 राम राम हरे राम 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 हरे हरे। यस अम्मिनी माताजी हरे कृष्णा माताजी यू कैन हरे कृष्णा माताजी हरे कृष्णा। हरे कृष्णा। अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच
मय्यावेश्य मनो मे मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः ये त्वक्षरमनिर्देश्यमव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् संनियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अध ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यथात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखः सुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मयि अर्पितमनो बुद्धिर्यो मद्भक्तः समे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्षः शुचिर्दक्षः उदासीनो गदव्यथः सर्वारम्भ परित्यागी यो मद्भक्तः समे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान् यः समे प्रियः समः शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्ण सुख दुःखेषु समः संगविवर्जितः तुल्यनिन्दा स्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धदाना मत्परमा भक्तास्तेऽतीव मे प्रियाः ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्ति योगो नाम 12ोऽध्यायः। हरि बोल माता जी। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे कृष्ण कृष्ण हरे राम हरे राम हरे राम राम हरे हरे। यस धरणीश्वरी माता जी। हरे कृष्ण। यस हरे कृष्ण। हरे कृष्ण। अथ 13ोऽध्यायः। अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञ एव च एतत् वेदितुम् इच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवान् उवाच इदं शरीरं कौन्तेय क्षेत्रम् इति अभिधायते एतत् यो वेत्ति तं प्राहुः क्षेत्रज्ञा इति तत्विदः। क्षेत्रज्ञानं ज्ञानं चापि मां विद्धि सर्वक्षेत्रेषु भारतः। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यज्ञानं मतं ममः तत्क्षेत्रं यच्चादृक्षः यद्विहारि यतश्चायत् सशायो यत्परभावस्य तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमो
तुमाविर्विनिश्चितः महाभूतायेन अहंकारो इंद्रियाणि दशैकं च 1 second Mataji, I think I missed. Mahabhutani ahankaro buddhiravyaktam eva chah indriyani dasaikam cha panchachendriya gocharaha icha devashya shukam dukkam shangata chetana dhritihi etak kshetram shamashena shavikaram udahridam amanitvam adambitvam ahimsa sanit arjavam आचार्योपासनं शौषं स्थैर्यं यात्मा विनिग्रहः इंद्रियार्थेषु वैराग्यम् अनहंकार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् अशक्तिर् अनाविश्वांग पुत्रधारा ग्रहदिषु नित्यं शमाचित्वम् इष्टानिष्टोपपत्तिषु मयि चानन्या योगेन भक्तिर्येवाभिचारिणी विविक्ता देशसेविक् आर्तिर्ज्ञान संसदि अध्यात्मा ज्ञान नित्यत्वं तत्त्वज्ञानार्थ दर्शनम् एतत् ज्ञानमिति प्रोक्तम् अज्ञानं यद्यतो न्यथ ज्ञेयं तत् यत्तत् प्रवक्ष्यामि यज्ञात्वामृतम् अश्नुते अनादिमत् परं ब्रह्मा नासत्तन्नासत् उच्यते सर्वथा पाणिपादं तत् सर्वतो शिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वम् अविर्ते तिष्ठति सर्वेन्द्रिया गुणाभासं सर्वेन्द्रिया विवर्जितम् अशक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरम् एव च सूक्ष्मवत् तद्विज् अविज्ञेयं दुरत्सं निक्ते च तत् अविभक्तं च भूतेषु विभक्तं एव च स्थितं भूता वृत्ते ज्ञेयं ग्रशिष्णो प्रविविष्णु च ज्योतिषामप्तज्योतिष तस्तामस परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यम् इति सर्वस्य विशिष्टितम् इति क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्ता एतत् विज्ञाय मद्भावयोपपद्यते प्रकृतिं पुरुषं चैव विद्यान् अनादिभुवापिः विक्रांश गुणां चैव विद्धि प्रकृति संभवान् कार्याकारणकृत्येव हेतु प्रकृति उच्यते पुरुषक्षुग दुःखेनां भोक्त्रेत् हेतुरुच्यते पुरुष प्रकृतिर्षोधिः भुङ्क्ते प्रकृतिर्जन्गुणान् कारणं गुणसङ्गोष्य सद्धास्य योनि जन्मसु उपदेशां ननु मन्थे च भारत भर्ता भोक्ता महेश्वरः परमाप्नेति चाप्योक्तिः देहेऽस्मिन् पुरुष पराः येयम् एवं वेति पुरुषं प्रकृतिं च गुणैषः सर्वत्र वर्तमानोऽपि नाशो भूयोऽभिजायते ध्यानेनात्मानि पश्यन्ति केचित् आत्मनाम् आत्मनः अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वं येन अजानन्तो श्रुत्वा ज्ञेयभय उपास्यते तेऽपि चातित्राण्यन्त्येव मृत्युं श्रुतिपरायणः यावत् संजायते किञ्चित् सत्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठं परमेश्वरं विनश्यत्वम् अविनाश्यन्तं यः पश्यति सा पश्यति समं पश्यन् हि सर्वत्र समावस्थितम् ईश्वरं नाहि नाशत्य आत्मानं ततो याति परं गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकारात्मं च पश्यति
यदा भूता पृथग्भावम् एकास्तम् अनुपश्यति तथा एव चाविष्णरं ब्रह्मा सम्पद्यते तरः अनादित्वा निर्गुणत्वात् परमात्मायम् अव्ययः शरीरस्थितो अपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्यं यत् साकर्ष्यं नोपलिपयते सर्वत्र वसितो देहे तथात्मानोपलिपयते यथा प्रकाश्य एकः कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारतः क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचाक्षुषः भूतप्रकृतिमोक्षं च ये विदुर्यान्ति परम् इति श्री भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्री क्षेत्रक्षेत्रज्ञ विभागयोगो नाम त्रयोदशोऽध्यायः। सर्वं कृष्णार्पणमस्तु। हरि बोल माता जी। हरे कृष्णा हरे कृष्णा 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 हरे हरे राम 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 हरे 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 राम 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 हरे हरे कृष्ण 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 हरे हरे। हरे कृष्णा मनीषा माता जी, आप प्लीज अनम्यूट। Yeah. Hare Krishna Mataji. Hare Krishna Mataji. Hare Krishna. Can you on your video, Mataji? Yes, one sec. Hare Krishna. Hare Krishna. Om Namo Bhagavate Vasudevaya. अथ चतुर्दशोऽध्यायः। श्री भगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानोत्तमं यज्ञात्वा मुनया सर्वे परां सिद्धिमितो गता इदं ज्ञानम् उपाश्रित्य मम साधर्म्यमागत सर्गेऽपि नोपजायन्ते प्रलये न व्यतन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवा सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तया सम्भवन्ति तासां ब्रह्म महद्योनि अहं बीजप्रदापिता सत्वं रजस्तमायेति गुणा प्रकृति संभवा निबध्नन्ति महाबाहो देहि देहि नमाव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशकं मया मनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजोरागात्मकं विद्धि कृष्णसङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन दैहिनं तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्वं सुखे संजयति रजकर्माणि भारत ज्ञानं प्रवृत्तं तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्वं भवति भारत रजसत्वं तमश्चैव तमः सत्वं रजस्तथा सर्वद्वारेषु देहि अस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्वमित्युत लोभ प्रवृत्तिरारम्भ कर्मणामाशमास्पृह राजस्तेतानि जायन्ते विवृद्धे भारतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च
तमस्ते तानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदुत्तमविदां लोकान् अमलान् प्रतिपाद्यते रजसि प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलीनस्तमसि मूढा योनिषु जायते कर्मणा सुकृते स्यायुः सात्विकं निर्मलं फलं रजस्तु फलं दुःखम् अज्ञानं तमसः फलं सात्वः संजायते ज्ञानं रजसो लोभ एव च प्रमाद मोहौ तमसो भावतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसा जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसा नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रीन् देहि देह समुद्भवान् जन्म मृत्यु जरा दुःखे विमुक्तो मृत्युमाश्नुते अर्जुन उवाच कैलिङ्गेऽस्त्रीन् गुणान् नीतान् अतीतो भवति प्रभो किमाचार कथं चैतां त्रीन् गुणान् अतिवर्तते श्रीभगवान् उवाच प्रकाशं च प्रवृत्तिं च मोहम् एव च पाण्डव न द्वेष्टि सम्प्रवर्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्ते इत्येवं यो व्यतिष्ठति नेङ्गते समा दुःख सुख स्वस्था समलोष्टाश्मकाञ्चन तुल्यप्रिया प्रियो धीरास् तुल्यनिन्दात्मसंस्तुति मानपामानयोस्तुल्यास् तुल्यमित्रारिपक्षस्यो सर्वरम्भ परित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समातीत्यान ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य व्ययस्य च शाश्वतस्य च धर्मस्य सुखसैकान्तिकस्य च ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभाग योग नाम चतुर्दशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 कृष्ण हरे कृष्ण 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 हरे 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 राम राम हरे Hare Krishna, dear devotees. After 18 chapter recitation, we have Arati to Bhagavad Gita. So please stay in the meeting after the recitation. Hare Krishna. Hare Krishna, Aishwarya Mataji, please unmute. Hare Krishna, Mataji. Can you hear me, Mataji? Yes, Mataji. It's my disturbance. Now it's okay. Hare Krishna. Om Namo Bhagavate Vasudevaya Atha Panchatashodhyayah Purushottama Yogaha Shri Bhagavan Vacha Urdhamoolamadash-shakam Ashwatham Prahuravyayam Chandamsi Yasya Parnani Yastam Veta Savetavet अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणा प्रवृत्ता विषया प्रवाला अधश्च मूलाननुसन्ततानि
कर्मानुबन्धीनि मनुष्यलोके न रूपमश्येह ततोपलभ्यते नान्तो न चातिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण कृतेन चित्वा तदा पदं तत्परिमार्गितव्यं यस्मिन् गताना निवृत्तन्ति भूया तमेव चाद्यं पुरुषं प्रपद्ये यदा प्रवृत्ति प्रसृतपुराणी निर्माणमोहाचितसङ्गदोष आध्यात्मनित्या विनिवृत्तकामा दण्डवैर्विमुक्ता सुगतोऽग्रसंजय गच्छन्दमूढा पदमव्ययं तत् न तत्पार्श्वेदे सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धामं परमं मम मामेवांशो जीवलोके जीवभूतसनातनः मनःशस्त्राणीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चापि उपरमति स्वरः गृहीत्वैतानि संयाति वायुर्गन्धान् इवाशयत् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयान् उपसेवते उत्क्रमान्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्ति आत्मनि अवस्थितं यतन्तो अपि अकृतात्मो नैनं पश्यन्त्यचेतसः यत् आदित्यगतं तेजो जगत्पाश्यति अखिलं यच्चन्द्रमासि यच्चाग्नौ तत्तेजो विधिमामकं गम् अविश्य च भूतानि धारयामि अहमोजसा उष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः अहं वैष्णवनरो भूत्वा प्राणिनां देहमाश्रितः प्राणापन्नसमायुक्तं पचामन्यं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानम् अपोहनं च वेदैष सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वात्विमो पुरुषौ लोके क्षर अक्षर एव च क्षरः सर्वाणि भूतानि कुतोऽस्तो अक्षर उच्यते उत्तमा पुरुषस्त्वन्य परमात्मेति उदाहृतः यो लोकात्रयम् अविश्य विभक्ति अव्ययीश्वरः यस्माक्षरम् अतीतो अहम् अक्षरात् अतिचोत्तमः अतोऽस्मि लोकवेदेश प्रतिता पुरुषोत्तमः यो माम् एव असामूढो जनादि पुरुषोत्तमं स सर्वविद्भजन्ति मां सर्वभावेन भारत इति गुह्यातपं शास्त्रम् इदम् उक्तं मया नघः इदं भूत्वा बुद्धिमान् स्यात् कृताकृत्यश्च भारतः ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याये योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। हरे कृष्णा हरे कृष्णा कृष्ण हरे कृष्ण हरे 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 राम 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 हरे हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे हरे राम राम हरे हरे। इस प्रभावती माता जी, प्रभावती सच्ची देवीदास माता जी, हरे कृष्ण हरे कृष्ण। प्रणाम। अथ षोडशोऽध्यायः दैवासुरसम्पदविभागयोगः। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायास्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दयाभूतेषु लोलुत्वं मार्दवं ह्रीरचापलम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पो अतिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चापि जातस्य पार्थ सम्पदमासुरीं दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव।
द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनाना विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मनोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्टूरं दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्से मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽपि जनवानस्मि पुण्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्या इत्यज्ञानामोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविताः स्तब्धाः धनमानमदान्विताः यजन्ते कामयज्ञैस्ते दम्भेन विधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्युम्शोऽभ्यसूयकाः तानहं दूषितः क्रूरान् संसारेषु नराधमान् क्षिपाम्य च श्रमशुभान् आसुरीष्व योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्रापैव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मात् ते तत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिः नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिम् यः शास्त्रमिदमुत्यज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्माच्चात्रं प्रमाणं ते कार्यकार्यव्यवस्थितो ज्ञात्वा sorry I missed it. तस्माच्चास्त्रं प्रमाणं ते कार्यकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिर्हसि sorry Mataji. No problem. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुरसम्पदविभागयोगो नाम षोडशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण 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 हरे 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 कृष्ण राम हरे राम राम हरे राम हरे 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 कृष्ण। Yes, Dharmeshwara Krishnadas Prabhuji. Yes, Prabhuji. Yes, Mataji. Thank you, Mataji. Hare Krishna. अथ सप्तदशमो अध्यायः
अर्जुन उवाच Prabhuji, 1 second, Prabhuji. I have unmuted everyone. No, it was not muted. Now can you please unmute, Prabhuji? Yes. अथ सप्तदशोऽध्यायः. Is my voice clear, Mataji? Yes, Prabhuji, clear. अर्जुन उवाच ये शास्त्रविधिम् उत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तम. श्रीभगवान् उवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु. सत्त्वा अनुरूपा सर्वस्य श्रद्धा भवति भारत. श्रद्धामयो अयं पुरुषो यो यत् श्रद्धा स एव स. यजन्ते सात्विका देवान् यक्षरक्षांसि राजसा प्रेतान् भूतगणांश्चान्ये यजन्ते तमसा जना. और शास्त्र विधि विहितं घोरं तप्यन्ते ये तपो जनाः दम्भा अहंकार संयुक्ता कामराग बलान्विता कर्षयन्त शरीरस्थं भूतग्राममचेतस. मां चैवान्त शरीरस्थं तान् विद्धि यासुर निश्चयान्. आहार सत्त्वपि सर्वस्य त्रिविधो भवति प्रिय. यज्ञस्तपस्तथा दानं तेषां भेदम् इमं शृणु. आयु सत्व बलारोग्य सुख प्रीति विवर्धना रस्या स्निग्धा स्थिरारिद्या आहारा सात्विक प्रिया. कट्व अम्ल लवणात्युष्ण तीक्ष्ण रुक्ष विदाहिन आहारा राजस श्रेष्ठा दुख शोकामय प्रदा. यातायामं गतरसं पूति पर्युषितं च यत् उच्छिष्टम् अपि चामेध्यं भोजनं तामसं प्रियम्. अफलाकांक्षिभिर्यज्ञो विधिदृष्टो य इज्यते यष्टव्यमेवेति मनः समाधाय स सात्विक. अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् इज्यते भरतश्रेष्ठं तं यज्ञं विद्धि राजसं. विधिहीनम् असृष्टान्नं मन्त्रहीनम् अदक्षिणं श्रद्धाव्यहितं यज्ञं तामसं परिचक्षते. देवद्विज गुरु प्राज्ञ पूजनं शौचम आर्जवम ब्रह्मचर्यम अहिंसा च शारीरम तप उच्यते. अनुद्वेगकरं वाक्यं सत्यं प्रियं हितं च यत् स्वाध्याय वस्यनं चैव वाग्मयं तप उच्यते. मनः प्रसाद सौम्यत्वं मौनम् आत्मविनिग्रह भाव संशुद्धिरेत्येत तपो मानसमुच्यते. श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरेः अफलाकांक्षिभिर्युक्तैः सात्विकं परिचक्षते. सत्कारमान पूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम्. मूढग्राहेण मात्मानो यत्पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदायतम्. दातव्यमिति यद्दानं दीयते अनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं. यत्तु प्रत्युपकारार्थं फलम् उद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम्. अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतम् अवज्ञातं तत्तामसमुदायतम्. ओम तत्सदिति निर्देशो ब्रह्मणस्त्रिविध स्मृत. ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिता पुरा. तस्माद् ओम इत्यदायत्य यज्ञदान तपक्रिया प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनाम्. तदित्य नभिसन्धाय फलं यज्ञ तपक्रिया दान क्रियाश्च विविधा क्रियन्ते मोक्षकांक्षिभिः. सद्भावे साधुभावे च सदित्येत्य प्रयुज्यते. प्रशस्ते कर्मणि तथा सच्छब्द पार्थ युज्यते. यज्ञे तपसि दाने च स्थिति सदिति चोच्यते. कर्म चैव तदर्थीयं सदित्येवाभिधीयते. अश्रद्धयाहुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह. ओम तत्सदिति
श्रीमद् भगवद गीता उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्रद्धात्रय विभाग योग नाम सप्तदशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे कृष्णा हरे हरे कृष्णा हरे हरे श्री राम राम हरे राम हरे हरे कृष्णा हरे कृष्णा हरे राम राम हरे हरे। अथ अष्टादशोऽध्यायः मोक्षसंन्यासयोगः। 1 second. अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं, त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः, सर्वकर्म फलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः, यज्ञदान तपः कर्म नात्याज्यामिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा, त्यागो हि पुरुषा व्याघ्रा त्रिविधः सम्प्रकीर्तितः। यज्ञदान तपः कर्म नात्याज्यं कार्यमेव तत्, यज्ञो दानं तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्य तु संन्यासः कर्मणो नोपपद्यते, मोहात् तस्य परित्यागः तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत्, स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन, संगं त्यक्त्वा फलं चैव सा त्यागः सात्विको मतः। न द्वेष्ट्या कुशलं कर्म कुशलेनानुषज्यते, त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न हि देहाभृता शक्यं त्यक्तुं कर्माण्यशेषतः, यस्तु कर्म फलत्यागी सा त्यागीत्यभिधीयते। अनिष्टमिष्टमिश्रं च त्रिविधं कर्मणः फलं, भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे, सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधं, विविधाश्च पृथक् चेष्टाः दैवं चैवात्र पञ्चमम्। शरीरावाङ्मनोभिर्यत् कर्म प्रारभते नरः, न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः, पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः। यस्य नाहं कृतो भावो बुद्धिर्यस्य न लिप्यते, हृत्वापि सा इमान् लोकान् नाहन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना, करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः। ज्ञानं कर्मं च कर्ता च त्रिधैवा गुणभेदथा, प्रोच्यते गुणसंख्याने यथा वच्छृणुतान्यपि। सर्वभूतेषु येनैकं भावमव्यक्तं
यमीक्ष्यते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् पृथक्त्वेन तु यज्ञानं नानाभावन् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम् यत्तु कृष्णवदेकस्मिन् कार्ये सक्तामहैतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम् नियतं सङ्गरहितम् आरागद्वेषतः कृतम् अफलाप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनपेक्ष च पौरुषं मोहादाराभ्यते कर्म यत्तत् तामसमुच्यते मुक्ता संगो न हमवादी धृत्युत्साहः समन्वितः सिद्ध्या सिद्धो निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फलप्रेषु लुब्धो हिंसात्मको शुचिः हर्ष शोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतः स्तब्धः शठो नैकृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं धृतिश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थ सात्विकी यया धर्मम् अधर्मं च कार्यं च कार्यमेव च अयथावत् प्रजानाति बुद्धि सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धि सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रिया क्रियाः योगेनाव्यभिचारिण्या धृति सा पार्थ सात्विकी यया तु धर्म कामार्थन् धृत्या धारयते अर्जुन प्रसंगेन फलकांक्षी धृति सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधः धृति सा पार्थ तामसी सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे अमृतमोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मा बुद्धि प्रसादजम् विषयेन्द्रिय संयोगात् यत्तद्दिग्रमृतमोपमं परिणामे विषमिव तत्सुखं राजसं स्मृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसामुदाहृतम् न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियावीशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावा प्रभवैर्गुणैः शमोधमास्तपः शौचं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्म कर्म स्वभावजम् शौर्यं तेजो धृति द्राक्ष्यं युद्धे चाप्यापलायनं दानमीश्वर भावश्च क्षात्रं कर्म स्वभावजम् कृषि गोरक्ष वाणिज्यं वैश्य कर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् स्वे स्वे कर्मण्यभिरता संसिद्धिं लभते नरः
स्वकर्म निरतः सिद्धिं यथा विन्दति तच्छृणु। यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावानियतं कर्म कुर्वन्नाप्नोति किल्बिषम्। सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः। असक्तः बुद्धि सर्वत्र जितात्मा विगता स्पृहः नैष्कर्म्य सिद्धिं परमां सन्न्यासेनाधिगच्छति। सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य च परा। बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयांस् त्यक्त्वा रागद्वेषौ व्युदस्य च विविक्तस्य विलघ्वाशी यथा वाक्काय मानसः ध्यानायोगपरो नित्यं वैराग्यं समुपाश्रितः। अहंकारं बलं दर्पं कामं क्रोधं च परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते। ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम्। भक्त्या मामभिजानाति यावान् यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम्। सर्वकर्माण्यपि सदा कुर्वाणो मद्व्याप्राशयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम्। चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव। मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वम् अहङ्कारात् न शोष्यसि विनङ्क्ष्यसि। यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैषा व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति। स्वभावजीन कौन्तेय निबद्धः स्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपितात्। ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्ररूढानि मायया। तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्। इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विमृशैतदशेषेण यथेच्छसि तथा कुरु। सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम्। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। इदं ते न तपस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां योऽभ्यसूयति। या इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैशत्य संशयः। न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि। अद्देश्यते च य इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टः स्यामि ते मतिः सामिति मे मतिः।
श्रद्धवान् अनसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम्। कच्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय। अर्जुन उवाच नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। संजय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादामिममाश्रम् अद्भुतं रोमहर्षणम्। व्यासप्रसादश्रुतवान् एतद्गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं। राजन् संस्कृत्य संवादामिममद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः। तच्च संस्कृत्य रूपम् अत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। Hare Krishna, please stay in the meeting. Now we are going to do Arati to Bhagavad Gita. Hare Krishna. Yes. Let us, all of us recite Hare Krishna Mahamantra together 3 times. Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Rama, Rama Rama, Hare Rama, Hare Hare, Hare Rama, Hare Rama, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Rama Rama Hare. Yes, Hare Krishna, Prabhuji, Sridhar Prabhuji, Hare Krishna. Can we do Arati? Yes, Mataji. Yes. Rama Rama Hare प्रभुपाद की जय। श्रीमद् भगवद गीता की जय। गीता जयंती महोत्सव की जय। यशोमती नंदना ब्रजवरनागरा गोकुलरंजना कान्हा। यशोमती नंदना ब्रजवरनागरा गोकुलरंजना यशोमती नंदना गोकुलरंजना कान्हा। यशोमती नंदना
गोपी परनधन मदन गोपी परनधन मदन मनोहरा कालिया दमन विदान कालिया दमन विदान यशोमती नंदन वृषभरनागर गोकुलरंजन यशोमती अमर हरिया नंद गोदन रघुवा नंद गोदन रघुवा गोविंद माधव नवनीत
Hare Krishna. Hare Krishna, everybody. Hare Krishna, Shobha Mataji. Hare Krishna, Prabhuji. Yes, we can hear. Yes, Prabhuji. Hare Krishna. Yes, welcome everybody. So thank you everybody for today was good participation. So I wish every Ekadashi we have this 10 to 1. All of you can participate. So we should cross 1,000 every time. Okay. So with the new year now, next one is going to come almost at the end of the year. So everybody participate. So Gita Jayanti is a very auspicious day. Gita Shastra Midam Punyam Yahat Patet Prayataya Punan Vishnu Padam Avapnoti. Anybody chants Bhagavad Gita regularly will attain the Vishnu Pada. Okay, so continue this habit. We read whole Bhagavad Gita today, but we can read one chapter a day and try to understand Bhagavad Gita. 2-3 hours it takes, make it a practice. And let us all enjoy, relish the Bhagavad Gita and share this message. Srila Prabhupada said something very interesting. He said, history will note what that Krishna conscious movement saved the whole world. Prabhupada said that. Now, how does Krishna conscious movement spread without Gita? Not possible. So everybody have to read Bhagavad Gita, understand. There is no book in the universe like Bhagavad Gita. Each and every word is for good of the humanity, each and every word. Okay, so please try to spread the message of Gita. Understand it. Chaitanya Mahaprabhu said, the Janma Sartha Kari Karo Paropkar. So Chaitanya Mahaprabhu requested us to take benefit of Bhagavad Gita and then spread it to the whole world. Okay, so congratulate you all participating. I hope many of you enjoyed. Many of you came for the first time today to chant Gita together. That was very wonderful. I congratulate you all. Okay, now make it a practice to daily chant Bhagavad Gita. Try to understand even every day 1 or 2 verses also in a day. If you do 2 verses in a day, 1 year, you will be able to understand Bhagavad Gita. So little offering to Shri Radha Govinda of chanting their Bhagavad Gita. Bhagavad Gita is Govinda himself is teaching how do we reach him. Isn't it wonderful? So we are taking advantage of that. Thank you very much for participating. Please keep chanting every day, 1 chapter, and I hope it's a matter of time. We'll all become wonderful devotees and go back to Krishna. Hare Krishna. Thank you. Hare There was Krishna. something I can add. On the Gita distribution, we had planned 1,000 sets of Gita. We almost have done 200. Still 800 sets are remaining. And still 15 days at the end of the month. And something more what I wished was that why not many of the devotees who are already chanting, reading Gita, become Gita distributors online. So you can purchase from us Bhagavad Gitas. This month will be very special rate. This rate will not continue because this is just at the scraping special rate we gave you. From next month, it is a little more than that. But that doesn't matter because I want all of you to not gift free. I want you to sell Bhagavad Gitas. And if you can sell Bhagavad Gita, that is very sustainable. People pay 500 rupees, 1,000 rupees for a cinema ticket.
What is there to buy purchase Gita at small rate, 200 to 50? Let people purchase Bhagavad Gita. And can't you convince 5 people to purchase Gita in a month? What kind of preacher are you? Correct? So good preacher means you convince people to pay the price. Not free means what no value. That shows you have no power. If you are really powerful, convince people to spend little money to buy Bhagavad Gita. That will show you are powerful. And then you do it for 5 Gitas in a month. That's all. Can't you do that? Next month again 5. Next month again. That is the book distributor. ISKCON has 1,000 book distributors around the world. They're not distributing free. They sell. In fact, free is kept in another category. We don't put them in competition. So if we can do that, that will be wonderful. It will be very sustainable. Month after month, month after month, every month, why not have 100 book distributors who actually sell 5 Gitas in a month? Keep it as a registration for book distributors. That is the minimum. And why not we have 1,000 book distributors like that? So every month, take 5 Gitas and then sell it. Okay? So that way, we can actually build the temple just by Gita distribution. That is so fantastic. Not the whole, at least small part of it. We can have one building dedicated, which will be built by Gita distribution. Take a try. Everybody can make it a point. Everybody has friends. Tell them you should read Bhagavad Gita. You say, I want to read. Okay, I can get you Bhagavad Gita. Fantastic. And we'll deliver to you. You can give it to your friends. Won't that be nice? Great. So we can do it. We can have thousands of book distributors like that. Okay, not 1 month, take 2 months to distribute 5 Gitas, but try make it more. So this month, maybe Gita Jayanti month, we can gift it. That's fine, but it's not practical every month. So to make more regular, I wish that you sell. Tell people, have Bhagavad Gita. Please read Bhagavad Gita. Okay, so that will be even more powerful. Okay, thank you. Thank you, everybody. And our beautiful temple is also will be a university where we're going to teach Bhagavad Gita. So in any way you can participate in making the temple happen practically. It's a big dream for all of us. We're really grateful to you. Okay? Hare Krishna, Hare Krishna. Hare Krishna. Hare Krishna, dear devotees. Thank you so much for joining with us for this recitation program. Thank you so much, all the reciters, for your wonderful seva today. As all of you know, that Gita Jayanti is a sacred day when Lord Krishna gave the immortal message to Arjuna in Kurukshetra around 5,000 years ago. So being today being Gita Jayanti and Mokshada Ekadashi, I would like to request you all to contribute to our for our upcoming temple. So it's very auspicious to give charity on Ekadashi day. And also today is very, very auspicious Gita Jayanti day. So I would request all of you, you can contribute according to your capacity. Many sevas are there. 1 brick to temple in your name. That will be also a great seva. So you can leave your number. Those who wants to donate, Prabhuji is going to share the link in the chat box. Those who wants to transfer to the bank account, you can leave your number in the chat box. We are going to send you the details, bank details. Hare Krishna. Thank you so much. I'll take leave, Mother. Hare Krishna. Yes, Prabhuji. They can on this one Arati. Yes, they can unmute. Hare Krishna, Prabhuji. Unmute ಮಾಡಬಹುದು ನೀವು ಅಲ್ಲಿ ಆರತಿ ಮ್ಯೂಟ್ ಆಗಿದೆ. Hare Krishna. Yes, many of you have given the numbers.
I'm going to send you the bank details for the donation. Yes, yes, Prabhuji has already shared the link. Hare Krishna, Sridhar Prabhuji, can you please unmute Arati? Kirtan is not audible, Prabhuji. Hare Krishna. Thank you, Harsha Prabhuji, Leela Mataji, and Shashikala Mataji, Neelamari Mataji for giving the number, Vasumati Ji, Monica Khanna, Ruchika Singh, Nalini Prakash, Vivek Garg, Ambika Krishnadas. Yes, Prabhuji. Ranjit Kumar, Mangala N. Yes. Thank you so much for giving your numbers. I'm going to send you the bank details of our ISKCON Mangalore. So you can contribute according to your desire, according to your wish. You can contribute. Please share the Aarti recording in WhatsApp group. Okay. Yes, they are not unmuting. Actually, there is a noise. They cannot hear it since. Happy Gita Jayanti to all, one and all. Hare Krishna. Thank you so much, Shobha Mataji, for your this wonderful seva screen sharing. Hare Krishna. Thank you so much, Mataji. Thank you, Amrita Mataji. Hare Krishna. Thank you, Mataji. Hare Krishna. Hare Krishna. Yes, those who wants to give number, they can leave their number in the chat box. I'll, for another 10 minutes, this meeting will be on. You can leave your number. Hare Krishna. Dharmeshwar Prabhuji, would you like to say something? Dharmeshwar Krishna Das Prabhuji, you have raised your hand. No, Mataji, nothing. It was earlier raised. Okay, okay, Prabhuji. Thank you. Thank you. Hare Krishna, Mataji. Hare Krishna. Yes, Renuka avare ಬೇರೆ ನಂಬರ್ ಇಂದ ಹಾಕಬಹುದು, no problem. Donated Mataji as per my capacity. Okay, Kiran, those who have donated, we are grateful for them. Thank you so much for your kind donation. Yes, I'm going to share the contact number of the concerned person. You can message him if you have any problem while donating. Yes, you can contact this number, Radha Prem Shamdas.
9019. Yes, you can message him if you have any doubts about transferring the money, or if you want any details regarding the donation, you can contact him, Radha Prem Shamdas. Hare Krishna. Thank you so much. Hare Krishna, Sridhar Prabhuji, meeting end madla. Hare Krishna.